मन्दारमाला कुलितालकायै कपालमालाङ्कितशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। प्रियाः श्रोतारः, संस्कृत साप्ताहिक्याः शिवरात्रि विशेषाङ्केऽस्मिन् भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। भवतां सहृदयानां मनोविनोदकरम् अङ्कम् आदाय पुनरेकदा उपस्थितोऽस्मि अहं दिव्यानन्द झाः। अयि सुधियाः श्रोतारः, कार्यक्रमस्य शुभारम्भः सुभाषितरत्नेन क्रियते। तच्च प्रस्तौति मम सहयोगिनी ऋचा झा। श्रूयतां भवद्भिः। परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं वर्जयेतादृशं मित्रं विषकुंभं पयोमुखम्। अर्थात पीठ पीछे कार्य को नष्ट करने वाले तथा सम्मुख मीठा बोलने वाले मित्र का उसी प्रकार त्याग कर देना चाहिए जिस प्रकार विष से भरे घड़े के मुख पर अगर दूध भी लगा हो तो भी उसे छोड़ दिया जाता है। अहो उचितम् एव उक्तं किल। मित्राणि, सम्प्रति अग्रेसरामः प्रसङ्गप्रभागं प्रति। प्रभागेऽस्मिन् अद्य शिवरात्रिपर्वणः अवसरे देवाधिदेवस्य भगवतो विश्वनाथस्य भावपूर्णं स्तवनं विदधाति अस्मदीयः सहयोगी गणेश हेगडे। अथ लिङ्गाष्टकम्। ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलभासितशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम्। देवमुनिप्रवरार्चितलिङ्गम् कामदहं करुणाकरलिङ्गम् रावणदर्पविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम्। सर्वसुगन्धिसुलेपितलिङ्गम् बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम्। नमः शिवायै च नमः शिवाय। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकीः वार्ताः आदाय उपस्थिता अस्ति मुदिता वेतालः। प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् वित्तमन्त्री निर्मला सीतारमणः लोकसभायां निजभाषणे व्यापकं विवरणं प्रदत्तवती यत् एषमः आयव्ययविवरणं देशस्य आर्थिकपरिवर्तने योगदानं प्रदास्यति। मणिपुरस्य मुख्यमन्त्री युमनाम खेमचन्दसिंहः बुधवासरे मणिपुरस्य जिरीबाम जनपदे विस्थापितजनान् अमिलत्। तेन मेतेई जनजातेः विस्थापितजनैः सह संवादो विहितः। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः सीपी राधाकृष्णनः, प्रधानमन्त्री नरेन्द्र मोदी च स्वामिनः दयानन्द सरस्वती वर्यस्य जयन्त्यवसरे तस्मै श्रद्धाञ्जलिम् अर्पितवन्तः। बांग्लादेशे सामान्य निर्वाचनेभ्यः 99,200 निर्वाचनक्षेत्रेषु मतदानं गुरुवासरे सञ्जातम्। पुरुषाणां 20-20 विश्वचषक क्रिकेट स्पर्धायां भारतेन नामीबिया दलं 93 धावनाङ्कैः पराजितम्। धन्यवादः। अयि मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कारप्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते राष्ट्रपतिसम्मानादिसभाजिताः दशावधानिनः श्रीमन्तः
उमामहेश्वर एन् महाभागाः। सम्प्रति अस्मदीय सहयोगिन्या झा निधिना साधितेन संवादमाध्यमेन जानीमः भारतीय ज्ञानप्रवाहं प्रति उमामहेश्वर महाभागानां विचारान्। अभिवादये मित्राणि, स्वागतमत्र भवतां भवतीनां च। प्रभागेऽस्मिन् समुपतिष्ठते आचार्यः डॉक्टर उमामहेश्वर एन् महाभागः। असौ सुधीः शब्दविद्यायाः मूर्तिः, शिष्टक्रियायाः स्फूर्तिः, भारती समुपासकः। अयं जनः रामायणस्य उपासनायां सदैव निरतः। वाल्मीकि विरचित रामायणस्य अखण्ड रामायण पारायणं सर्वदा हि अनुष्ठीयमाणः रामायणे विशिष्टां गवेषणां विदधाति। रामायणम् इति ग्रन्थः जनजीवने प्रेरणायाः स्रोतः भूत्वा दीर्घकालं प्रवहति। काव्यानां नाटकानां च विषयनिदर्शने रामायणम् अद्वितीयमस्ति। रामादिवत् प्रवर्तितव्यं न रावणादिवत् इति उपदेशाः प्रचारं प्राप्नुवन् कर्म आदर्श धर्माणां त्रिवेणीं प्रवाहयन्ती रामायणकथा आदिकाव्यमिति कथ्यते। तर्हि कथं राष्ट्रनिर्माणे रामायणस्य भूमिका वर्तते? सर्वेभ्यः प्रणामः। आर्ये प्रणतोऽस्मि। विशेषतः आकाशवाणी श्रोतृभ्यः सर्वेभ्योऽपि मम नमस्काराः। सत्यं भवत्या समुदितं। तत्र रामायणम् अस्माकं राष्ट्रस्य ग्रन्थः। भवत्या एव उक्तरीत्या राष्ट्रस्य भूमिकानिर्माणे रामायणस्य पात्रं किम् इति। अवश्यं रामायणतः एव महत् पात्रमस्ति। प्रत्येकमपि राष्ट्रस्य स्वीयं किञ्चन तत्त्वं भवति। विना तत्तत्त्वं न तद् राष्ट्रं जीवति। यथा विना विज्ञानं जपान् देशः, विना तन्त्रज्ञानं चैना देशः, विना वाणिज्यम् अमेरिका देशः, विना राजकीयं यूरोप् देशः जगतीतले जीवितुं नार्हति। तद्वदेव भारतस्यापि किञ्चित् विशिष्टं तत्त्वमस्ति। तत् तत्त्वं विना जगतीतले भारतस्यापि सत्त्वं न भवति। तदेव भारतस्य तत्त्वं धर्मः इति। तादृशधर्मतत्त्वमुपाश्रित्य प्रवृत्तः आद्यः नन्तव्यः ग्रन्थः रामायणं। रामायणस्य प्रत्येकस्मिन् अपि सर्गे जीवातुभूतः अंशः भवति धर्मः एव। तत्र रामो विग्रहवान् धर्मः इत्येव उच्यते। भारतस्य अन्तरङ्गभूतं प्राणायितं तु धर्मः एव। अतः धर्मसर्वस्वस्य धर्मस्य सर्वाङ्गस्यापि विचारशक्तिः रामायणे एव क्रियते। अतः विना रामायणं राष्ट्रस्य अस्तित्वमेव नास्ति। अतः राष्ट्रनिर्माणे धर्मस्य परमप्राधान्यं वर्तते। एवमेव रामादिवत् प्रवर्तितव्यं न रावणादिवत् इत्येव भवत्या उल्लेखः कृतः। एतस्य वाक्यस्य महती भूमिका वर्तते। रामादिवत् प्रवर्तितव्यम् इत्युक्ते कथं रामादिवत् प्रवर्तनम् इत्युक्ते वस्तुतः तत्र रामगुणाः ये सन्ति तेषु गुणेषु केचन वा गुणाः अस्माभिः अनुपालनीयाः इति तत्र तात्पर्यं। तदेव अत्र कथ्यते। तत्र रामगुणविस्तारः एव रामायणकाव्यमिति। आदौ षोडशगुणाः ये तत्र उपावर्णिषता ते गुणाः एव आद्यन्तं काव्ये विस्तार्यन्ते। तेषां गुणानाम् अनुसन्धानेन भावसंस्कारः, भावसंस्कारतः जीवसंस्कारः, तेन वस्तुतः राष्ट्रसंस्कारः, जनानां तत्र निर्माणम्, एतत् सर्वमपि तेन जायते। तदा राष्ट्रं वस्तुतः धर्मराष्ट्रं जायते। तदर्थं रामायणस्य राष्ट्रनिर्माणे सुमहती भूमिका च वर्तते। अतः रामायणमाश्रित्य बह्व्यः परम्पराः एव समुत्पन्नाः इति अस्माभिः ज्ञातुं शक्यते। महोदय, भवता प्रतिपादितं यत् राष्ट्रनिर्माणे रामायणस्य भूमिका वर्तते एव। रामायणमुद्दिश्य बहव्यः परम्पराः प्रादुरभवन् इत्यपि भवता प्रोदीरितं। तर्हि का सा परम्परा? एवमार्ये, अवश्यं रामायणस्य काचन सुमहती परम्परा वर्तते। तस्य विषये किञ्चित् विवक्ष्यामि। वाल्मीकिरामायणमिति अस्माभिः ज्ञायते। आदिकाव्यम्, अनादिनायकस्य आदिकाव्यमिदम्, आदिकवेः महाकाव्यं। वाल्मीकिरामायणमेव स्वयं काचन परम्परा। तत्र तदाश्रित्य बहवो हि ग्रन्थाः आदेशमाविश्वं प्रवृत्ताः सन्ति। कम्बरामायणं, तुलसीरामायणम्, अध्यात्मरामायणम्, आनन्दरामायणं, चम्पूरामायणम्, एवं रामायणदर्शनमिति, सीतारावणसंवादझरी इति भट्टिकाव्यं, रावणवधः इति काव्यम्, एवं बहुधा काव्यानि, सहस्रशः काव्यानि, ग्रन्थाः रामायणमुपाश्रित्य प्रवृत्ताः। किं बहुना केवलं पद्यकाव्येन, पद्यकाव्ये, गद्यकाव्ये, चम्पूकाव्येषु, मुक्तकेषु, चित्रकाव्येषु, नानाप्रकारकेषु साहित्येषु रामायणस्य कृतपदत्वमस्ति। तेन रामायणमुपाश्रित्य कवयः स्वयम् आत्मनः समुज्जीवनं प्राप्नुवन्ति। तथा काचित् शक्तिरस्ति, तथा
जीवसत्त्वं रामायणस्य वर्तते इति अस्माभिः ज्ञातव्यं। न केवलं संस्कृतभाषायां मातृभाषास्वपि तथा रामायणस्य सुमहती परम्परा वर्तते। अत्र देशकालयोः भेदं विना सर्वदेशेषु सर्वकालेषु सर्वदापि सम्पूजितः अयं ग्रन्थः रामायणग्रन्थः। अत्र दृश्यताम् न केवलं मूलग्रन्थानां परम्परा, व्याख्यानपरम्परा अपि सुमहती वर्तते। रामानुजीयं, तत्र गोविन्दराजीय, तनिश्लोकी, माहेश्वरतीर्थे आदि व्याख्यानानि, तत्र कथकव्याख्यानं वा, एवं बहुधा व्याख्यानानि रामायणमुपाश्रित्य प्रवर्तन्ते। किमपि तत्र पुस्तकम् अथवा कमपि ग्रन्थमुपाश्रित्य चिन्तयेम चेत् तस्य द्वितीयग्रन्थाः कदाचित् न भवितुमर्हन्ति, परन्तु रामायणस्य तथा नास्ति। रामायणस्य तथा शक्तिरस्ति, अतः स्वयमेव सा काचित् परम्परा। तत्र रामभक्तिः, कदाचित् रामभक्तिः, रामशक्तिः, रामव्याप्तिः इत्येतत् सर्वम् अतिशय्य कदाचित् रामायणमेव इतोपि विशिष्टं स्यात् इति वयं वक्तुं शक्नुमः। तथा रामायणस्य काचित् महती परम्परा अस्माभिर्विलोक्यते। अतः राष्ट्रे कञ्चन विशिष्टं भावम् अत्र एषा परम्परा निर्माति, सैव राष्ट्रस्य महती शक्तिर्भवति इत्येवम् अहं साम्प्रतम् अभिप्रैमि। रामायण परम्परामुद्दिश्य भवता सम्यक् प्रतिपादितं। पुनश्च उक्तं यत् कञ्चित् विशिष्टम् अंशम् एषा परम्परा प्रतिबिम्बयति। तर्हि मनसि जिज्ञासा वर्वर्ति यत् राष्ट्रिय भावैक्यनिर्माणं कथं रामायणात् सम्भवेदिति। एवं राष्ट्रियभावैक्यमिति अत्यन्तं महत्त्वपूर्णो विषयः। तत्र आचारभेदः, व्यवहारभेदः, आहारभेदः, संस्कृतिभेदः एवं विचारभेदः सुमहान् अस्मिन् देशे वर्तते इति हेतोः एकत्र अस्माभिः ऐक्यभावः अवश्यम्, ऐक्यम् अस्माभिः अवश्यम् उपासनीयं। तत्र राष्ट्रियभावैक्यमेव अस्माभिः तथा वेदितुं शक्यते, अन्यथा गतिः नास्ति। अतः राष्ट्रियभावैक्यं प्रतिपादयितुं, स्रष्टुं, निर्मातुं, सर्वदापि समुज्जीवयितुं रामायणस्य महती शक्तिरस्ति इत्यस्माभिरवगन्तुं शक्यते। तत् कथमित्युक्ते केवलं ग्रन्थपरम्परासु रामायणं न, तत्र चित्रकला, नृत्यकला, शिल्पकला, सङ्गीतं, नाटकं, वाद्यसङ्गीतं वा एवं नानाविधकलाः स्युः। इदानीन्तनचित्रोद्यमे वा स्यात्, सर्वत्रापि सुमहती भूमिका रामायणस्य अस्माभिः अवश्यं विज्ञायते। कश्चित् कलावित् नूतनं यत्किमपि करोति चेदपि तत्र रामायणस्य किञ्चित् पात्रं स्यादिति सः अवश्यं मनुते। तथा शक्तिरस्ति। व्यतिरेकतया अपि किञ्चित् दृश्यतां। राष्ट्रियभावैक्ये रामपूज्यभावः, रामपरिवारपूज्यभावः अस्माभिः यथा ज्ञायते तथा अन्यथापि अस्माभिः एकं द्रष्टव्यं। सम्पूर्णदेशे कस्मिंश्चिदपि राज्ये, कस्याञ्चिदपि संस्कृतौ, कस्यापि जनस्य वंशवृक्षे कैकेयी इति नाम अस्ति किम्? कस्याश्चित् स्त्रियाः नाम मन्थरा इति भवति किम्? कोऽपि जनः आत्मनः रावणः इति नाम भवतु इति चिन्तयति किम्? नास्ति। परन्तु रामः, लक्ष्मणः, भरतः, सुमन्त्रः, दशरथः इत्यादीनि नामानि बहूनां सहस्रशः जनानां नामानि भवन्ति। सा शक्तिः वस्तुतः रामस्य शक्तिः, रामायणस्य शक्तिः। तच्छक्त्या एव भावैक्यं किञ्चन निर्मीयते समग्रे राष्ट्रे, तदस्माभिरवगन्तव्यं। न केवलं जनानां नामसु, प्रदेशानां, नगराणां, ग्रामाणां नामस्वपि रामकेन्द्रितनामानि बहूनि सन्ति। अतः रामहितं नाम सः धर्महितविचारः एव भवति, तदस्माभिरवगन्तव्यं। कन्याकुमारीतः कश्मीरपर्यन्तं, कच्छतः कामचलपर्यन्तं सम्पूर्णभारते रामभावः नितान्तं विद्योतते, तदस्माभिर्विज्ञातव्यम्। अतः राष्ट्रियभावैक्यं न केवलं विश्वभावैक्यनिर्माणेऽपि रामायणस्य सुमहती भूमिका वर्तते। अतः देशस्य सर्वविधभेदविचारान् तत्र विनाश्य तत्र ऐक्यविचारः प्रवर्धनीयो भवति। तदर्थं रामायणं राष्ट्रस्य महती शक्तिः। राममन्दिरकाले इदं सर्वैः अपि साक्षात्कृतम् अस्माभिः। अतः रामतत्त्वप्रचाराय रामायणस्यापि प्रसारः करणीयः। तेनैव राष्ट्रियभावैक्यविकासः जायते। एवं धन्यतामहमर्पयामि। नमो नमः। भवन्तः अमूल्यमपि स्वकीयं नैजं समयं कल्पितवन्तः। एतदर्थम् आकाशवाणी पक्षतः पुनरपि धन्यतावचांसि आविष्करोमि। इयमहं निधि झा। आचार्याणाम् उमामहेश्वर एन् महाभागानां वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृतप्रेमिणः, आगच्छन्तु संस्कृतदिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृतसंवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी पुनीत त्रिपाठी। केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेड़ी महोदयः, कुलसचिवः प्रोफेसर आर् जी मुरलीकृष्णश्च
थाईलैण्ड देशस्थस्य बैंकॉक नगरस्य यात्रायाः अवसरे शिल्पकॉर्न विश्वविद्यालये स्थापितं संस्कृताध्ययन केन्द्रं केन्द्रीय संस्कृत विश्वविद्यालयस्य विदेशीय केन्द्ररूपेण विकसितुं महत्वपूर्णां सहमतिं प्राकटयत्। अस्मिन् दिशि सहमति पत्राणाम् आदानप्रदानं शीघ्रमेव भविष्यति इति च निर्णीतम्। कविकुल गुरु कालिदास संस्कृत विश्वविद्यालयस्य संस्कृत भाषा साहित्य विभागेन भारतीयं मनोविज्ञानम् इति विषयम् अवलम्ब्य 2023 फरवरी 13 दिनाङ्के रामटेक नगरे एकदिवसीया राष्ट्रिय संगोष्ठी आयोजिता। भारतीयस्य मनोविज्ञानस्य मुख्यधाराः पातञ्जल योगदर्शने योगवासिष्ठ ग्रन्थे च स्पष्टतया दृश्यन्ते इति तु सर्वैः सुविदितमेव। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि सहृदयाः श्रोतारः, विदितमेव यदद्य शिवपार्वत्योः विवाहोत्सवः शिवरात्रिपर्व सश्रद्धं सोल्लासं च अशेष देशे जगति च अनेकत्र आमान्यते। तस्मादद्य बालमनोवल्लरी प्रभागे शृणुमः एतत्सम्बद्धाम् एव अपूर्वां कथामेकाम्। ताञ्च रुचिकर शैल्या प्रस्तौति साधना शर्मा। नमः शिवाय पलः महाशिवरात्रेः पर्वणः हार्दिकी शुभकामना। हिमालयराज्ञः कन्यायाः नाम पार्वती आसीत्। एकदा देवर्षि नारदः तस्याः भविष्यं दृष्ट्वा अवदत् यत् अस्याः पतिः विरक्तः दिगम्बरः भस्मधारी अलङ्काररहितः भविष्यति। एतत् श्रुत्वा सर्वेऽपि बान्धवाः चिन्तिताः अभवन्, यतोहि राज्यकन्यायाः कथम् एषः योग्यः। किन्तु अनन्तरं नारदः ज्ञापयति यत् एतत् सर्वम् अपि लक्षणं गच्छति शिवे। सः विरक्तः किन्तु करुणामयः, सः दिगम्बरः किन्तु ज्ञानमयः। ततः पार्वती दृढसङ्कल्पेन तपः अकरोत्, अन्ते शिवं प्राप्नोति। तयोः विवाहः जातः। तर्हि बालाः अस्याः कथायाः सन्देशः यत् एकदृष्ट्या एव निर्णयः न करणीयः। कदाचित् एकदृष्ट्या दोषः भवति, अन्यदृष्ट्या सः गुणः अपि भवितुम् अर्हति। ओम नमः शिवाय बालाः। अहो रुचिकरा शिवकथा। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी सुषमा कुमारी प्रस्तौति फाल्गुनमास वसन्तर्तुपरकं संस्कृत हिंदी गुजराती भाषा संगमम्। प्रथमं वाक्यमस्ति, फाल्गुन मास वसंत ऋतु का सुहावना समय लेकर आता है। संस्कृत भाषायां फाल्गुन मासः वसंत ऋतुः आगमनं सूचयति। गुजराती भाषा में फागण मास वसंत ऋतुनो सुंदर समय लावे छे। द्वितीयं वाक्यमस्ति, इस महीने में प्रकृति रंगों और फूलों से सज जाती है। संस्कृत भाषायां अस्मिन् मासे प्रकृतिः पुष्पैः शोभते। गुजराती भाषा में होलीनो पावन त्योहार फागण मासमा मनावाय छे। तृतीयं वाक्यमस्ति, होली का पावन पर्व फाल्गुन मास में मनाया जाता है। संस्कृत भाषायां होली नामकः उत्सवः फाल्गुन मासे आयोजयति। गुजराती भाषा में होलीनो पावन त्योहार फागण मासमा मनावाय छे। धन्यवादः। साधु। भाषा संगमोऽयं स्यात् नूनम् आह्लादकरः ज्ञानवर्धकश्च। प्रियाः श्रोतारः, भवद्भिः सह संवादप्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रमविषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति nsdsanskrit@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्।